ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమణ్యవఉతోత ఇషవే నమః. నమస్తే అస్తు ధన్వనే బాహుభ్యాముతతే నమః. యాత ఇషు శివతమా శివం బభూవతే ధనుః. శివాశరవ్యాయాతవతయా నో రుద్రమృడయా. యాతే రుద్రశివా తనూరఘోరా పాపకాసిని. తయా నస్తనువాశంతమయా గిరిశంతాభిచాకశీః. యామిషం గిరిశంత హస్తే బిభరిషస్తవే. శివాంగిరిత్రతాంకురు మాహి గుంషీః పురుషం జగతో. శివేన వచసా త్వా గిరిశాచ్చావదామసి. యథా నః సర్వమిజ్జగదయక్ష్మగుం సుమనా అసతో. అధ్యవోచదది వక్తా ప్రథమో దైవ్యోభిషకో. అహీగుశ్చ సర్వాంజంభయన్ సర్వాశ్చ యాతు ధాన్యః. అసోయస్తామ్రో అరుణ ఉత బభ్రుస్సు మంగళః. ये चेमागुं रुद्रा अभितो दिक्षुः सिताः सहस्रसो वै शागुं हेडयीमहे. असह्यो वसर्पति नीलग्रीवो विलोहितः. उतैनं गोपा अदृशन्नदृशन्नुदहार्यः. उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः. नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे. अधो ये अस्य सत्त्वा नो हन्तेभ्यो करन्नमः. प्रमुञ्चदन्वनस्त्वमुभयोरात्नीयोर्जां. याश्च ते हस्त इषवः पराता भगवो वप. अवतत्यधनुस्त्वं सहस्राक्षसते शुदे. निसीर्य शल्यानां मुखा शिवो नः सुमना भव. विद्युन्धनुः कपर्धिनो विशल्यो बाणवागुं उता. अनेसन्नस्य शव आभुरस्य निषङ्गदिः. याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः. तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा. नमस्ते अस्त्वायुधाय नातताय धृष्णवे. उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने. परिते धन्वनो हेतिरस्मान् ऋणक्तु विश्वतः. अधो य इषुदिस्तवारे अस्मन्निधेहितो. शम्भवे नमः. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो. वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः. सस्पिञ्जराय द्विषीमते प्रधीनां पतये नमो नमो. बब्लुषाय विव्याधिनेन्नानां पतये नमो नमो. हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो. भवस्य हेत्यै जगतां पतये नमो नमो. रुद्राय तताविने क्षेत्राणां पतये नमो नमः. सूताय हन्त्याय वनानां पतये नमो नमो. रोहिताय स्थपतये वृक्षाणां पतये नमो नमो. मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो. भुवन्तये वारिवस्कृता यौषधीनां पतये नमो नमः. उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः. कृत्स्नवीताय धावते सत्त्वनां पतये नमः. नमः सहमानाय नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः. ककुभाय निषङ्गिने नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः. ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो. निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो. वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो. निचेरवे परिचरायारण्यानां पतये नमो नमः. श्रुकाविभ्यो जिगागुं सद्यो मुष्णतां पतये नमो नमः. सिमध्यो नक्तञ्जरभ्यः प्रकुन्तानां पतये नमो नमः. उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः. इषुवध्यो दन्वाविभ्यश्च वो नमो नमः. आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः. आयच्छद्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः. आसीनेभ्यश्च यानेभ्यश्च वो नमो
नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो तावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः गणाभ्यस्तृगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः गणाभ्यस्तृगुंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृद्भ्यो दन्तकृद्भ्यश्च वो नमो नमो मृगयेभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्धिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरिसीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे च जिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापकल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नम आशिषेनाय चाशुरधाय च नमः शूराय चावविन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च वरण्याय च नमो धृष्णवे च प्रपुरुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमस्तीक्ष्णे तवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाक्याय च नमः ईरिण्याय च प्रबध्याय च नमः किगुंशिलाय च क्षयनाय च नमः ईरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्धिने च पुलस्तये च नमो गोष्ट्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पन्याय च पन्नसद्याय च नमोपगुरमाणाय च भिघ्नते च नमः आख्यिदते च प्रख्यिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता
येषां पुरुषाणां येषां पशूनां माभेर्मा रोमो येषां किञ्चना ममतो याते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्धिने क्षयद्वीराय प्रवरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पृष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरायते पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नवतपूरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधितदेव ब्रूह्यता च नः सर्व यच्छद्य बरुहाः स्तुहि सुतङ्गत्वसदयुवानं मृगन्न भीममुपहत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिरवृणक्त्वपरित्वेषस्य दुर्मतिरघायोः अवस्थिरा मगवध्यस्तनुस्वमीढ्वस्तोकायतनयाय मृडया मीडष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रतागहि विगिरिधविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषां सहस्रयोजने वधन्वानि दन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्रितिकण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवाश्रितिकण्ठादिवगो रुद्रावुपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनानो ये पथां पदि रक्षया इलभृतायव्युधः ये तीर्थानि प्रचुरन्ति शुकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि दन्वसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो तेचीर्दशोद्वा स्तेभ्यो नमस्ते नो मृडयन्तु ते यन्विष्णो यश्च नो द्वेष्टितं वो जम्भे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनो उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नो यो अप्सु यवोषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु ॐ एते सहस्रमहितं पाशामुद्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व ॐ सदाशिवोम ॐ शान्ति शान्ति शान्तिः ॐ अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः जुम्नेर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च माधीतिञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे वोचश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ॐ अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः जुम्नेर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधीतिञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च
मे परोगुंसि च मे शरीराणि च मे जैश्चं च माधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जयमा च मे महिमा च मे परिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मे अर्धं च मे अर्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे सिंच मे मयश्च मे प्रियंच मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रंच मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणंच मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वंच मे महच्च मे संविच्च मे ज्ञात्रंच मे सोश्च मे प्रसोश्च मे सीरंच मे लयश्च मे अर्थंच मे मृतंच मे यक्ष्मंच मे नावयश्च मे जीवातुश्च मे दीर्घायुत्वंच मे न मित्रंच मे भयंच मे सुगंच मे शयनंच मे सूषा च मे सुदिनंच मे ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सिग्धिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मौद्धित्यं च मे रयिश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णतरं च मे ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सिग्धिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मौद्धित्यं च मे रयिश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षुतिश्च मे पूयवाश्च मे अन्नं च मे क्षुश्च मे व्रीहयश्च मे व्यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियंगवश्च मे नवश्च मे श्यामागाश्च मे नीवाराश्च मे अस्माच मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आपश्च मे विरुधश्च मे वोषधयश्च मे कृष्णपच्चञ्च मे कृष्णपच्चञ्च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे येमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे अश्विनौ च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे जौश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च मे उपागुंसुश्च मे अन्तर्यामश्च मे इन्द्रवायवश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धी च माग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मर्तुग्रहाश्च मे दिग्राह्याश्च मे इन्द्राग्निश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे माहेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हारियोजनश्च मे इत्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्णियाश्च मे शुचश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे दिशवणे च मे द्रोणकलशश्च मे वाजव्यानि च मे पूतभृच्च माधवनीयश्च माग्नेर्धञ्च मे हविर्दानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे बभृदश्च मे स्वकाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे जौश्च मे शक्वरी रङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे जुश्च मे दीक्षा च मे तपश्च मे अर्थुश्च मे व्रतञ्च मे होरात्रयोर्वृष्ट्या बृहद्वदन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे गर्भाश्च मे वत्साश्च मे त्रिविश्च मे गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रिवी च मे दित्यवाच त्रिविश्च मे त्रवी च मे ॐ गर्भाश्च मे वत्साश्च मे त्रिविश्च मे त्रियवी च मे दित्यवाच मे दित्यौयी च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योही च मे पश्चवाच्च मे पश्चौही च मे उक्षा च मे वशा च मार्षभश्च मे वेहश्च मे नट्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पन्ताम्
गर्भाश्च मे वत्साश्च मे त्रिविश्च मे त्रियवीच मे दित्यवाश्च मे दित्यौवीच मे पञ्चाविश्च मे पञ्चावीच मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाश्च मे तुर्योवीच मे पष्ठवाश्च मे पष्ठौईचमवुक्षा च मे वशा च म अर्षभश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् पानो यज्ञेन कल्पताम् यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् स्तोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे त्रिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे चत्वारिंशश्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चाञ्चाजनश्चाञ्चश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुग्धा मदानि पशुगुंषि सद्विश्वे देवासूक्तवाचः पृथिवीमातर मामाहि गुंषेर्मधुमदिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नु वदन्तु। ओम शान्तिः शान्तिः शान्तिः।